नमस्ते समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। जनसंपर्क कार्यक्रमे दिल्ली राज्य मुख्यमन्त्रिणं श्रीमती रेखा गुप्ता महोदयाम् आक्रन्दं गुजरात राज्यस्य राजकोट राजेश सकरिया खिम्जी भाई इति आगस्कारिणं रक्षपुरुषाः अगृह्णन्। बुधवारे प्रभाते सपाद 8 समये एव मुख्यमन्त्रिणः कार्यालये आगत्य आक्रमणश्रमम् अजायत। प्रथमशुश्रूषां स्वीकृत्य मुख्यमन्त्री श्रीमती रेखा गुप्ता सक्रियरूपेण कर्मव्यापृता अस्ति। आगस्कारिणं प्रति वधश्रमे रक्षपुरुषसङ्घः व्यवहारं स्वीकृतवान् च। क्षीरोत्पन्नमेखलायां अस्मिन् वित्तवर्षे 80% निर्यातवर्धना रेखाङ्किता इति केन्द्रसर्वकारः। अतीत 24-द्विसहस्रतमवर्षमपेक्ष्य अस्मिन् वर्षे 80% वर्धना एव निर्यातविषये समागता अस्ति। अमेरिका, UAE, सौदी, बांग्लादेश, भूटान प्रभृतिषु राष्ट्रेषु एव क्षीरोत्पन्नानि निर्यातं कुर्वन्ति। 1929-तमवर्षादारभ्य क्षीरोत्पन्नमेखलायां भारतराष्ट्रं प्रथमस्थानम् अलङ्करोति। आगोल क्षीरोत्पादनविपण्यां भारतस्य योगदानं 25% भवति। धन्यवादः।